श्रीसूक्तम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषानहम् अश्वपूर्वां रथमज्जां हस्तिनादप्रबोधिनीं श्रियं देवीमपह्वये श्रीर्मा देवी जुषदाम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्धां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां विशसा ज्वलन्तीं त्रयं लोके देवदुष्टामुदाराम् तां पद्मदेवीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां वृणे आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उवैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमूर्तिं ददातु मे क्षुत्पिपासामलान् ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् अभूतिमसमर्द्यम् च सर्वानिर्नुद मे गृहात् गन्धद्वारान्तुराधर्षाम् नित्यपुष्टाम् करेषिणीम् ईश्वरेगम् सर्वभूतानां तामिहोपह्वये श्रियम् श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकोतिं वाचः सत्यमसेमहे असोनागुं रूपमन्नश्च मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं भासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लीतमस मे गृहे निज देवीं मातरं त्रियं वासय मे कुले आर्द्रां व्यक्करिणीं विष्टिं सुवर्णां हेममालिनीम् सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानहम् यस्वजः प्रेतो भूत्वा दुहितायाज्यमन्वहम् श्रियः पञ्चदशश्च श्रीकामः सततं जपेत् आनन्दः कर्दमश्चैव चिक्लेत इति विस्तृताः अशयश्चे त्रयः पुत्रा स्वयं श्रीरेव देवता पद्मानने पद्मभूरो पद्माक्षे पद्मसम्भवे त्वं मां भजस्व पद्माक्षीं येन सौख्यं लभाम्यहम् अश्वदायी च गोदायी धनदायी महाधने धनं मे जुषदां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं मस्त्यस्याजा विगोरदम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम् चन्द्राभां लक्ष्मीमीशानां सूर्याभां त्रियमेश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्तु ते वैनते यसोमं पिब पुत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां त्रिसोक्तं जपेत् सदा वर्षन्तु ते विभावर्दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषोजिः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुमनोनुकूले त्वत्पाद पद्मं महि सन्निधस्व या सा पद्मासनस्था विपुलकटितरी पद्मपत्रायताक्षी गम्भीरा वर्तनाभिस्तनवर्णपिता शुभ्रवस्तोत्तरीय लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणकचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासे भूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्थकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां
त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्चा प्रसन्ना मम सर्वदाम् वराङ्कुशोपासनभीतिमुद्रां करैर्वहन्तीं कमलासनस्ताम् आलार्ककोटिप्रतिभान् द्विनेत्रां भजेऽहमम्बां जगदीश्वरीं ताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवे नारायणि नमोऽस्तुते महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषानहम् अश्वपूर्वां रथमज्जां हस्तिनादप्रबोधिनीं श्रियं देवीमपह्वये श्रीर्मा देवी जुषदाम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्धां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां विशसा ज्वलन्तीं त्रयं लोके देवदुष्टामुदाराम् तां पद्मदेवीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उवैतु मां देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमूर्तिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् अभूतिमसमर्द्यम् च सर्वानिर्नुद मे गृहात् गन्धद्वारान्तुराधर्षां नित्यपुष्टां करेषिणीम् ईश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियम् श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकोतिं वाचः सत्यमसेमहे असोनागुं रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं भासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लीतवस मे गृहे निज देवीं मातरं त्रियं वासय मे कुले आर्द्रां व्यक्करिणीं विष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानहम् यस्वजः प्रेतो भूत्वा दुहितायाज्यमन्वहम् श्रियः पञ्चदशश्च श्रीकामः सततं जपेत् आनन्दः कर्दमश्चैव चिक्लेत इति विस्तृताः अशयश्चैत्रयः पुत्रा स्वयं श्रीरेव देवता पद्मानने पद्मभूरो पद्माक्षे पद्मसम्भवे त्वं मां भजस्व पद्माक्षीं येन सौख्यं लभाम्यहम् अस्वदायी च गोदायी धनदायी महाधने धनं मे जुषदां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अस्त्यस्याजा विगोरदम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम् चन्द्राभां लक्ष्मीमीशानां सूर्याभां त्रियमेश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्तु ते वैनते यसोमं पिब सोमं पिबत पुत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां त्रिसोक्तं जपेत् सदा वर्षन्तु देवि भावरदिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्म द्विषोजिः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षे
विश्वप्रिये विष्णुमनोनुकूले त्वत्पाद पद्मं महि सन्निधस्व या सा पद्मासनस्था विपुलकटितरी पद्मपत्रा यताक्षी गम्भीरा वर्तनाभिस्तनवर्णमिता शुभ्रवस्तोत्तरीय लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणकचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासे भूतसमस्तते पवनितां लोकैकदीपाङ्कुरां श्रीमन्मन्थकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदां वराङ्कुशोपासनभीतिमुद्रां करैर्वहन्तीं कमलासनस्ताम् आलार्ककोटिप्रतिमां द्विनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवे नारायणि नमोऽस्तुते महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्।